श्रीपादुकासहस्रं प्रस्तावपद्धतिः श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। सन्तः श्रीरङ्गपृथ्वीश सन्तः श्रीरङ्गपृथ्वी च सन्तः श्रीरङ्गपृथ्वी च चरणत्राणशेखराः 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 जयन्ति भुवनत्राण जयन्ति भुवनत्राण जयन्ति भुवनत्राण पदपङ्कजरेणवः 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 भरताय परं नमोऽस्तु तस्मै भरताय परं नमोऽस्तु तस्मै भरताय परं नमोऽस्तु तस्मै प्रथमोदाहरणाय भक्तिभाजाम् प्रथमोदाहरणाय भक्तिभाजाम् प्रथमोदाहरणाय भक्तिभाजाम् यदुपज्ञमशेषतः पृथिव्याम् यदुपज्ञमशेषतः पृथिव्याम् यदुपज्ञमशेषतः पृथिव्याम् प्रथितो राघवपादुकाप्रभावः प्रथितो राघवपादुकाप्रभावः प्रथितो राघवपादुकाप्रभावः वर्णस्तोमैर्वगुळसुमनः वर्णस्तोमैर्वकुलसुमनः वर्णस्तोमैर्वकुलसुमनः वासनामुद्वहन्तीं वासनामुद्वहन्तीं वासनामुद्वहन्तीम् आम्नायानां प्रकृतिमपराम् आम्नायानां प्रकृतिमपराम् आम्नायानां प्रकृतिमपराम् संहितां दृष्टवन्तं संहितां दृष्टवन्तं संहितां दृष्टवन्तं पादे नित्यप्रणिहितधियं पादे नित्यप्रणिहितधियं पादे नित्यप्रणिहितधियं पादुके रङ्गभर्तुः पादुके रङ्गभर्तुः पादुके रङ्गभर्तुः त्वन्नामानं मुनिमिह भजे त्वन्नामानं मुनिमिह भजे त्वन्नामानं मुनिमिह भजे त्वामहं स्तोतुकामः त्वामहं स्तोतुकामः त्वामहं स्तोतुकामः दिव्यस्थानात् त्वमिव जगतीं दिव्यस्थानात् त्वमिव जगतीं दिव्यस्थानात् त्वमिव जगतीं पादुके गाहमाना पादुके गाहमाना पादुके गाहमाना पादन्यासं प्रथममनघा पादन्यासं प्रथममनघा पादन्यासं प्रथममनघा भारती यत्र चक्रे भारती यत्र चक्रे भारती यत्र चक्रे योगक्षेमं सकलजगतां योगक्षेमं सकलजगतां योगक्षेमं सकलजगतां त्वय्यधीनं सजानन् त्वय्यधीनं सजानन् त्वय्यधीनं सजानन् वाचं दिव्यां दिशतु वाचं दिव्यां दिशतु वाचं दिव्यां दिशतु वसुधाश्रोत्रजन्मा मुनिर्मे वसुधा श्रोत्रजन्मा मुनिर्मे
वसुधा श्रोत्रजन्मा मुनिर्मे नीचेऽपि हन्त नीचेऽपि हन्त मम मूर्धनि निर्विशेषम् मम मूर्धनि निर्विशेषम् तुङ्गेऽपि यन्निविशते तुङ्गेऽपि यन्निविशते निगमोत्तमाङ्गे निगमोत्तमाङ्गे प्राचेतस प्रभृतिभिः प्राचेतसप्रभृतिभिः प्रथमोपगीतं स्तोष्यामि रङ्गपतिपादुकयोर्युगं तत् रङ्गपतिपादुकयोर्युगं तत् धत्ते मुकुन्द धत्ते मुकुन्द मणिपादुकयोर्निवेशात् मणिपादुकयोर्निवेशात् वल्मीकसम्भवगिरा समतां ममोक्तिः गङ्गाप्रवाहपतितस्य कियानिव स्यात् रत्योदकस्य यमुना सलिलाद्विशेषः विज्ञापयामि किमपि प्रतिपन्नभीतिः प्रागेव रङ्गपति विभ्रमपादुके त्वां व्यङ्क्तुं क्षमाः सदसति विगताभ्यसूयाः सन्तस्पृशन्तु सदयैः हृदयैस्तुतिं ते अश्रद्धधानमपि नन्वधुना स्वकीये स्तोत्रे नियोजयसि मां मणिपादुके त्वं देवप्रमाणमिह रङ्गपतिस्तथा त्वे
रङ्गपतिस्तथा त्वे तस्यैव देवी तस्यैव देवी पदपङ्कजयोर्यदा त्वं पदपङ्कजयोर्यथा त्वं यथाधारं विश्वं गतिरपि च यदाधारं विश्वं गतिरपि च यस्तस्य परमा तमप्येकाधत्से दिशसि च गतिम् तमप्येकाधत्से दिशसि च गतिं तस्य रुचिराम् कथं सा कंसारेः द्रुहिणहर दुर्बोधमहिमा कवीनां क्षुद्राणां त्वमसि मणिपादुस्तुतिपदम् श्रुतप्रज्ञा सम्पत् महितमहिमानः कति स्तुवन्ति त्वां सन्तः श्रुतिकुहर कण्डूहरगिरः अहं त्वल्पस्तत्त्वत् यदिह बहुजल्पामि तदपि त्वदायत्तं रङ्गक्षितिरमण पादावनिविदुः कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः।